गोविन्दो गोविन्दापतिः मरीचेन्द्रमनो हंसः सुवर्णो भुजगोत्तमः हिरण्यनाभस्तुतः पद्मनाभः प्रजापतिः अमृतः सर्वदृक्सिंहः सन्दाता सन्तिमास्तिरः अजो दुर्मर्शनश्शास्ता विश्रुतात्मा सुरारिः गुरुर्नमो नमः सत्य सत्य पराक्रमः निमिषो निमिषस्पति वाचस्पतिरुदारतिः अग्रणे ब्राह्मणे श्रीमान् न्यायो नेता समेरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रवर्तनः संवर्तको वह्नि अनिलोदरणीधरः सुप्रसादः प्रसन्नात्मा विश्वसृग्विश्वभुग्विभुः सत्कर्ता संस्कृतः साधुः संख्येयो प्रमेयात्मा विशिष्टा शिष्टकृत्युते सिद्धार्थ सिद्धसङ्कल्पः सिद्धिः सिद्धसाधनः